श्रीगणपति अथर्वशीर्षोपनिषत्। भद्रम् कर्णेभिः शृणुयाम देवाः, भद्रम् पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः यशेम देवहितम् यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षम् तत्त्वमसि, त्वमेव केवलम् कर्तासि, त्वमेव केवलम् धर्तासि, त्वमेव केवलम् हर्तासि, त्वमेव सर्वम् खल्विदम् ब्रह्मासि, त्वम् साक्षादात्मासि नित्यम्। ऋतम् वच्मि, सत्यम् वच्मि, अवत्वम् माम्, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानोचानामशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचोद्ध्वात्तात्, अवाधरात्तात्, सर्वतो माम् पाहि पाहि समन्तात्। त्वम् वाङ्मयस्त्वम् चिन्मयः, त्वमानन्दमयस्त्वम् ब्रह्ममयः, त्वम् सच्चिदानन्दाद्वितीयोऽसि, त्वम् प्रत्यक्षम् ब्रह्मासि, त्वम् ज्ञानमयो विज्ञानमयोऽसि। सर्वम् जगदिदम् त्वत्तो जायते, सर्वम् जगदिदम् त्वत्तस्तिष्ठति, सर्वम् जगदिदम् त्वयि लयमेष्यति, सर्वम् जगदिदम् त्वयि प्रत्येति। त्वम् भूमिरापो नलो निलो नभः, त्वम् चत्वारि वाक्परिमिता पदानि, त्वम् गुणत्रयातीतः, त्वम् कालत्रयातीतः, त्वम् देहत्रयातीतः, त्वम् मूलाधारस्थितोऽसि नित्यम्, त्वम् शक्तित्रयात्मकः, त्वाम् योगिनो ध्यायन्ति नित्यम्। त्वम् ब्रह्मा, त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमा त्वम् ब्रह्मभूर्भुवः सुभरो। गणादीम् पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः, अर्धेन्दुलसितम् तारेण रुद्धम्, एतत्तव मनुस्वरूपम्, गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानम्, संज्ञा सन्धिः, सैषा गणेशविद्या, गणः ऋषिः, निचृद्गायत्री छन्दः, गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तम् चतुर्हस्तम् पाशमङ्कुशधारिणम्, रदम् च वरदम् हस्तैर्बिभ्राणम् मूषकध्वजम्, रक्तम् लम्बोदरम् शूर्पकर्णकम् रक्तवाससम्, रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम्, भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम्, आविर्भूतम् च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः। ॐ नमो व्रातपतये, नमो गणपतये, नमः प्रमथपतये, नमस्ते अस्तु लम्बोदराय, एकदन्ताय, विघ्नविनाशिने, शिवसुताय, वरदमूर्तये नमो नमः। एतदथर्वशीर्षम् योधीते, स ब्रह्म भूयाय कल्पते, स सर्वविघ्नैर्न बाध्यते, स सर्वत्र सुखमेधते, स पञ्चमहापापात् प्रमुच्यते, सायमधीयानो दिवसकृतम् पापम् नाशयति। प्रातरधीयानो रात्रिकृतम् पापम् नाशयति। सायम् प्रातः प्रयुञ्जानो अपापो भवति। सर्वत्राधीयानोऽपविघ्नो भवति। धर्मार्थकाममोक्षम् च विन्दति। इदमथर्वशीर्षमशिष्याय न देयम्। यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनाद्यम् यम् काममधीते तम् तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स साग्नी भवति। चतुर्थ्यामनश्वम् जपति स विद्यावान् भवति। इत्यथर्वणवाक्यम्। ब्रह्माद्यावरणम् विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वम् लभते स सर्वम् लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्याम् प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते। महादोषात् प्रमुच्यते। महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति। य एवम् वेद इत्युपनिषत्। ॐ भद्रम् कर्णेभिः शृणुयाम देवाः। भद्रम् पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितम् यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः।